श्रीगणेशाय नमः। अथ श्री शिव विष्णु स्तोत्र। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः। विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरिभक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन। संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात्। अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे। यथान्तरं न पश्यामि तेन तौ दिशतः शिवम्। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे। शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः। जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः। तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः। विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं। न निजं निजवद्भाति अन्तःकरणजृम्भणात्। अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः। संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं। न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे। शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं। न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरिभक्तवत्सल। लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण। ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत। जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन। मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः। त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं। त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः। जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः। तापहर्ता नभो दीपो नामान्येतानि यः पठेत्। प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः। विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं। न निजं निजवद्भाति अन्तःकरणजृम्भणात्। अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः। संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे। यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे। शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरिभक्तवत्सल। लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। श्री शिव विष्णु स्तोत्रम्। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं। न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहम् अजोऽस्मि किमतः परं। व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः। एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि। यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरि भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरकः नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री चन्द्र अष्टाविंशति नाम स्तोत्रम्। चन्द्रस्य शृणु नामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशुः ओषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः। नक्षत्रनायकः शम्भुः शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा।